गरम होगी भैया, घी गरम हो गया। वही शुरुआत से छोड़िए और लौटते समय उधर वाले पर ही गिराइएगा, उधर वाले। ओम प्रजापतये स्वाहा। इदं प्रजापतये नमः। ओम इंद्राय स्वाहा। इदं इंद्राय नमः। ओम अग्नये स्वाहा। इदं अग्नये नमः। ओम सोमाय स्वाहा। इदं सोमाय नमः। ओम भू स्वाहा। इदं वायवे नमः। ओम भुवः स्वाहा। इदं सूर्याय नमः। ओम स्वः स्वाहा। इदम अग्नये नमः। बस जल छिड़किए तीन बार अग्नि में। ओम यथा प्रहाणं कवचं मार्गं देवघातानां शान्तिर्भवद्वारिणाः। ॐ सन्नदेवीरभिष्टापो भवन्ति ते संयुरभिस्रवन्तु नः। सबके 10। पकड़ पकड़ लेके, सबका अलग अलग, सबका अलग अलग। चप्पल न छूट जाए। सभी लोग अपने सामने रखेंगे, कुंड के ऊपर नहीं, न पैर पे रखेंगे, न कुंड के ऊपर न पैर पे। ॐ गणानां त्वा गणपतिगं हवामहे, प्रियाणां त्वा प्रियपतिगं हवामहे, निधीनां त्वा निधिपतिगं हवामहे। वसो मम आहमजानि गर्भधत्वं जासि गर्भधम्म। श्रीमन्महागणाधिपतये नमः स्वाहा। ॐ श्रीष्ठते लक्ष्मीस्मते वहरात्रे पार्श्वे नक्षत्राणि रूपस्य सर्वलोकैवैशाणे महालक्ष्मी स्वाहा। नवग्रह सब ध्यान करिए। के आस पास डोले गजानन हमसे न बोले, मंदिर के आस पास डोले गजानन। हरि ओम सूर्याय नमः स्वाहा। ॐ चंद्रमासे नमः स्वाहा। ॐ भौमाय नमः स्वाहा। ॐ बुधाय नमः स्वाहा। ॐ शुक्राय नमः स्वाहा। ॐ गुरुवे नमः स्वाहा। ॐ सन्नो देवी विश्वापो भवन्ति कैसयुरविस्रवन्तु नः स्वाहा। ॐ रां राहुवे नमः स्वाहा। ॐ कें केतवे नमः स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्नां मृत्योर्मुक्षीमामृतात् स्वाहा। ॐ नमो भगवते वासुदेवाय स्वाहा। जल छिड़कें। यथा प्रहाणं कवचं मार्गं घातानां शांतिर्भवद्वारिणाः। तीन बार अग्नि में।